मित्राणि नमो नमः संस्कृत भारत्या संचाल्यमानायाम् अभ्यास कालबोधिनी इति पुस्तकस्य अभ्यासं वयं कुर्वन्तः अस्मा इदानीं अग्रिमं अभ्यासं कुर्मः एतेषां प्रश्नानां उत्तरं वदन्तु आवरणे विद्यमानस्य शब्दस्य साहाय्येन प्रथमम् एकं वाक्यम् अस्ति अनन्तरम् आवरणे एकः शब्दः अस्ति शब्दस्य साहाय्येन प्रश्नस्य उत्तरं वक्तव्यं यथा भवान् भवती विद्यालयं गच्छति वा आवरणे आम् इति दर्शितमस्ति अतः उत्तरं भवति आम् अहं विद्यालयं गच्छामि अग्रे अभ्यासं कुर्मः भवान् भवती पठति वा न न अहं न पठामि भवान् भवती पेटिकाम नयति वा न न अहम पेटिकाम न नयामी भवान भवती प्रश्न पृछति वा आम आम अहम प्रश्न पृछा भवान भवती संस्कृतं जानाति वा आम् आम् अहं संस्कृतं जानामि भवान् भवती योगासनं करोति वा आम् आम् अहं योगासनं करोमि भवान् भवती चित्रगीतं शृणोति वा

మధుర ఇచ్చామి భవాన్ ఆసందే వా న న అహం ఆసందే భవతి నూతనం వాహనం వా ఆం ఆం అహం నూతనం వాహనం క్రీనా ಮಿತ್ರಾಣಿ ಉತ್ತಮ ಪುರುಷೆ ಮಿತ್ರ ಎಂತ ವಯಂಪುರುಷವಚನಂತ ಇಹುವಚನೂ ಕಥಂಭಿ ಪರಿಶೀಲ ಉತ್ತಮಪುರುಷು ವಚನ ಜು ಅಷ್ಟ अहं स्मरामि वयं स्मरामः अहं प्रेषयामि वयं प्रेषयामः अहं गायामि वयं गायामः अहं स्थापयामि वयं स्थापयामः अहं भवामि वयं भवामः एवं तिष्ठामः स्मरामः प्रेषयामः इत्येवं क्रमेण उत्तमपुरुषबहुवचनरूपाणि भवन्ति इति वयं ज्ञातवन्तः इदानीं तद्विषये एव एकम् अभ्यासं कुर्मः उत्तमपुरुषस्य उचितरूपेण रिक्तस्थानं पूरयन्तु यथा अहं वदामि वयं वदामः अहं हसामि वयं हसामः अहं पिबामि वयं पिबामः अहं लिखामि वयं लिखामः अहं धावामि वयं धावामः अहं पश्यामि वयं पश्यामः अहं नयामि वयं नयामः इदानीम् अग्रिमम् अभ्यासं कुर्मः अत्र आरम्भे उत्तराणि दत्तानि सन्ति ಎಷ್ಟಾಂ ಉತ್ತರಾ ಪ್ರಶ್ನವಾಕ್ಯಾಂ ವದಂತು ಯಥ ನ ವಯಂ ಕ್ರಿಕೆಟ್ ನ ಕ್ರೀಡಾ ಎರಡಸ್ತಿ ಉತ್ತರ ಪ್ರಶ್ನ ಕ್ರಿಕೆಟ್ ಕ್ರೀಡಾ ಇವ प्रथमम् उत्तरवाक्यं श्रुत्वा अनन्तरं प्रश्नवाक्यं करणीयम् अग्रे आम् वयं महामस्तकाभिषेकार्थं गच्छामः भवन्तः भवत्यः महामस्तकाभिषेकार्थं गच्छन्ति वा आम् वयम् गृहपाठं लिखामः भवन्तः भवत्यः गृहपाठं लिखन्ति वा न वयम् अद्य अत्र न तिष्ठामः भवन्तः भवत्यः अद्य अत्र तिष्ठन्ति वा आम् वयं प्रतिदिनं कार्याणि कुर्मः भवन्तः भवत्यः प्रतिदिनं कार्याणि कुर्वन्ति वा न वयं प्रातःकाले दूरदर्शनं न पश्यामः भवन्तः भवत्यः प्रातःकाले दूरदर्शनं पश्यन्ति वा आम् वयं कथां पठामः भवन्तः भवत्यः कथां पठन्ति वा आम् वयं सम्यक् स्मरामः भवन्तः भवत्यः सम्यक् स्मरन्ति वा आम् वयं भरतनाट्यम् इच्छामः भवन्तः भवत्यः भरतनाट्यम् इच्छन्ति वा आम् वयं तन्त्रीवार्ताः प्रेषयामः भवन्तः भवत्यः तन्त्रीवार्ताः प्रेषयन्ति वा न वयम् अधिकं कटु न खादामः भवन्तः भवत्यः अधिकं कटु खादन्ति वा अग्रे विशेषसूचना अस्ति जानीता भवन्तः जानन्तु इति एषा सूचना अस्ति केषाञ्चित् धातूनां रूपाणि किञ्चित् विशिष्टानि भवन्ति पूर्वं यथा आसन् तथा एव भवन्ति इति न किञ्चित् भिन्नानि अपि रूपाणि भवन्ति तानि च यथा करोति

अग्रिमः अभ्यासः अस्ति आवरणे विद्यमानस्य क्रियापदस्य उचितं रूपम् उपयुज्य पूर्णं वाक्यं वदन्तु यथा छात्राः संस्कृतं जानाति छात्राः संस्कृतं जानन्ति वैद्याः चिकित्सां करोति वैद्याः चिकित्सां कुर्वन्ति जनाः वस्त्राणि क्रीणाति जनाः वस्त्राणि क्रीणन्ति भगिन्यः भावगीतानि शृणोति भगिन्यः भावगीतानि शृण्वन्ति बालकाः प्रयत्नेन ज्ञानं प्राप्नोति बालकाः प्रयत्नेन ज्ञानं प्राप्नुवन्ति वानराः फलानि गृह्णाति वानराः फलानि गृह्णन्ति सैनिकाः देशसेवां सैनिकाः देशसेवां कुर्वन्ति एते पुस्तकानि ददाति एते पुस्तकानि ददति धीराः तरणं कर्तुं शक्नोति धीराः तरणं कर्तुं शक्नुवन्ति बालकाः उच्चैः रोदिति बालकाः उच्चैः रुदन्ति ते चित्रं लेखितुं शक्नोति ते चित्रं लेखितुं शक्नुवन्ति वयम् अग्रिमे पाठे मेलिष्यामः नमो नमः